ॐ श्री गुरुभ्यो नमः। हरि ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमम् दशकम् प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् च। एवन्तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिम् चक्रे पूर्वकल्पोपमानाम् सोऽयम् चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशाम् पुनरहर्मुखकृत्य तुल्याम् सृष्टिम् करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषाम् च परायुषाम् तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकम् परार्धमतिवृत्य हि वर्ततेऽसौ तत्रात्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरेण च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरम् समेयुः तदेतमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिम् प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तम् परिसुप्तशक्तिः व्रजेन तत्राखिलजीवधामा चतुर्युगाणाम् च सहस्रमेवम् त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वाम् किल विश्वनाथ विबुध्य च त्वम् जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददात दृष्टिम् ततः स्वदीयादयिनाभिरन्ध्रात् उदंशिदम् किञ्चन दिव्यपद्मम् निलीन निःशेषपदार्थमालाङ्क्षङ्क्षेपरूपम् मुकुलायमानम् तदेतदम्भोरुहकुट्मलन्ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतम् परितः स्फुरद्भिः स्वधाम बिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरौ विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिम् निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् चेति अष्टमम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ
श्रीमन्नारायणीयम् नवमम् दशकम् जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितम् कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निःसहायो ह्यहम् कुतस्विदिदमम्बुजम् समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणम् सम्भवेत् इति स्म कृतिनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनम् न तु कलेवरम् दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतम् तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुङ्मनिस्फुरितमेखलम् सुपरिवीतपीताम्बरम् कलायकुसुमप्रभङ्गलतलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्या दृशोः कुरुष्वदियमाशु मे भवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितः स्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहानमदनुग्रहम् कुरु तपश्च भूयो विधे भवत्वखिलसाधने मयि च भक्तिरत्युत्कटेत्युदीर्यगिरमादधा मुदितचेतसौ वेधसम् शतम् कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलम् मदिबलम् च पूर्वाधिकम् उदीक्ष्य किल कम्पितम् पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपातसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीम् प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनम् नाम नवमम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् दशमम् दशकम् सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुगमयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान्
मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविदानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिम् च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितम् परिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत् यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्ट भवदाकृतिरुद्रसङ्घः सम्पूर्यमान भुवनत्रयभीतचेताः मा प्रजा सृजतपश्चर मङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिगारः क्रतमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्तमञ्च वाणी विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामदमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजान गणाचतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन् उपायमथ देहमजो विभज्य श्रीपुंसभावमभजन्मधु तद्वधूभ्याम् ताभ्याम् च मानुषकुलानि विवर्धयन्स्त्वम् गोविन्दमारुतपुरेश निरन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनम् नाम दशमम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकादशम् दशकम् सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोन्यनैः श्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमन्तम् भवतो निकेतम् मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषाम् च चित्ते पदमापकूपः सर्वम् भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिम् भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान्
तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ सम्रम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात कृपन्यगादीः त्वदीयभृत्यावथ काश्यपातौ सुरारिवीरा उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषान्यरुन्धान् निजवासनान्थौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियांष्मां सलिले निमज्य चचार गर्वात् विनदन् गदावान् ततो जलेशात् सदृशम् भवन्तम् निशाम्य बभ्राम गवेषयंस्त्वाम् भक्तैकदृश्यः सकृपानिधे त्वम् निरन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् चेति एकादशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् द्वादशम् दशकम् वराहावतारवर्णनम् भूम्युद्धरणवर्णनम् च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणम् भवदङ्घ्रिसेवातुष्टाशयम् मुनिजनैः सह सत्यलोके कष्टम् प्रजा सृजति मय्यवनिर्निमग्नास्थानम् सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भूः अम्भोरुहाक्षतव पादयुगौ व्यचिन्तेत् हा हा विभो जलमहन्यपिबम् पुरस्तात् अद्यापि मज्जति मही किमहम् करोमि इत्थम् त्वदङ्घ्रियुगलम् शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विदिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनाद उपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयम् विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोनः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलम् तदनु सङ्कुलनक्रचक्रम्
भ्राम्यत्तिमिङ्गिलकुलङ्कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते सौवेशितान् झटिति कूटकितिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् तं श्राङ्कुरेण वसुधा मदधाः सलीलम् अभ्युद्धरन्नथ थरान् दशणाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलाज्जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरणवर्णनम् चेति द्वादशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् त्रयोदशम् दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षम् तावत् वरद भवदन्वेषणपरम् चरन्तम् साम्वर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन्तनुजमपि निन्दंस्तव बलम् समायावि विष्णुर्हरति भवदीयौ वसुमती प्रभो कष्टम् कष्टम् किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तम् सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयम् मृग इति हसन्तम् बहुतरैः दुरुक्तैर्विध्यन्तन्दिति सुतमवज्ञाय भगवन् महीम् दृष्ट्वा दंष्ट्रा शिरसि चकिताम् स्वेन महसा पयोधावाथाय प्रसभमुदयुङ्क्थामृतविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिषे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघातात् भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचनम् महाचक्रम् स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति त्वयिच्छिन्दत् एनत्करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदम् स्वाम् समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्त्वपि कुशगनचक्षुषि घृतम्
चतुर्होतारोऽङ्घ्रौ सृगपि वदने चोदरयिडा गृहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभोरोमो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैर्हृत्यादिस्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यम् सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगम् मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनम् नाम त्रयोदशम् दशकम् समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् चतुर्दशम् दशकम् कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनम् चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्ब्रम् विलसत्केलिसरोजपाणिपद्मम् हसितो लसिताननौ विभो त्वम् वपुराविष्कुरुषे स्म कर्दमाय सुवते पुलकावृताय तस्मै मनुपुत्रेन्दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्तममागतिप्रतीक्षम् मनुनोपहृताम् च देवहूतिम् तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्याम् दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयम् नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सी निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानाम् प्रथयिष्यन् परमात्मतत्त्वविद्या वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितम् त्वम् परिपाहि माङ्गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानम् नाम चतुर्दशम् दशकम् समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् पञ्चदशम् दशकम् कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृद् भक्तियोगस्तु सक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या
कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाच्यते पूरुषोऽयम् यदि तु सजति तस्यान्तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः विमलमतिरुपातैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढन् दिव्यभूषायुधङ्गम् रुचितुलिततमालम् शीलयेतानुवेलम् कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघप्रज्ञचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् श्रीजितो बाललाली विशति गृहसक्तो यातनां मय्यभक्तः कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोपगामी मयि निहितमकामं कर्म दूतपथार्थम् कपिलतनुर्तित्वन् देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिम् कृतनुतिमनुगृह्य त्वङ्गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहूत्या त्वत्पदां भोजभक्तिम् सकलभयविनेत्रीं सर्वकामोपनेत्रीम् वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेष्वत्त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते हरि ओम्।